नमवावकृष्णा जिनङ्कृष्ण अवधूनोति धूनोत्यवकृष्णा जिनङ्कृष्णा जिनमवधूनोति कृष्णा जिनमिति कृष्णा जिनम् अवधूनोति धूनोत्यवावधूनोति म इमे धूनोत्यवावधूनोति मे धूनोति म इमे धूनोति धूनोति म एव इव मे धूनोति धूनोति म एव एवास्मै लोका लोका अस्मा एवैव अस्मै लोकाः अस्मै लोका लोका अस्मा अस्मै लोकाः प्रीता प्रीता लोका अस्मा अस्मै लोकाः प्रीताः लोका लोकाः प्रीता अभीष्टा अभीष्टा प्रीता लोका लोका प्रीता अभीष्टा भवन्ति भवन्त्यभीष्टा प्रीता प्रीता अभीष्टा भवन्ति अभीष्टा भवन्ति भवन्त्यभीष्टा अभीष्टा भवन्ति अभीष्टा इत्यभि इष्टाः भवन्तीति भवन्ति एव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्री श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परमन्धनन्नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्पदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्पाङ्गे सौम्यलक्ष्मीः मयुतो विजयता सर्वसाम्राज्यलक्ष्मीः यमावीधाक्षोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभ शतसंवत्सरं दीर्घमायुः कल्याणनिधये कटनिवासाय श्रीनिवासाय म